राधे राधे। सर्वे कथं सन्ति? अहं सर्वेषां प्रिया सोमा। मम पाकशालायां स्वागतम्। अद्य अहं मैगी एतस्य निर्माणं करोमि। बहुदिनात् अनन्तरं पुनः अहं रन्धनशालायाम् आगच्छामि। आगच्छन्तु मित्राणि, सर्वे वयं पश्यामः किं किम् आवश्यकं। तर्हि अधुना अहं दर्शयामि। सर्वे पश्यन्तु, पलाण्डुः अस्ति, कर्तनं कृत्वा अहं सर्वं स्थापयामि। सुण्डी अस्ति, बीन्स् अस्ति, मरीचिका अस्ति, अनन्तरं रक्तफलम् अस्ति, पलाण्डु, बीन्स्, धान्यकपत्रं, मरीचिका, शाकपुष्पं, सुण्डी। तर्हि इदानीम् अहं ग्यासचुल्लिकायाः उपरि पात्रं स्थापयामि, किञ्चित् तैलं ददामि। तैलं दत्वा सर्वप्रथमं पलाण्डुं स्थापयामि तैलस्य मध्ये। इदानीं पलाण्डोः भर्जनं भवति। अनन्तरं भर्जनं यदा सम्यक् अभवत् तदनन्तरं व्यञ्जनानि सर्वाणि दातव्यानि। तर्हि इदानीं सर्वाणि व्यञ्जनानि दातव्यानि मया। इदानीं मिश्रणं करिष्यामि, भर्जनं करोमि। भर्जनं सम्यक् रूपेण अभवत्, लवणं ददामि। लवणं दत्वा रक्तफलं ददामि। इदानीं सर्वाणि व्यञ्जनानि मिश्रणानि भवन्ति। अस्तु, इदानीम् अहं जीरकचूर्णं, कृष्णमरीचिकाचूर्णं द्वयं ददामि। दत्वा एव मिश्रणं करोमि। मिश्रणं कृत्वा इदानीं जलं ददामि। सर्वे किञ्चित् अधिकमपि जलं दातुं शक्नुवन्ति। अहं एवं एकचषकपरिमितं जलं ददामि। अनन्तरम् एतस्य मैगी दत्वा मिश्रणं करोमि। सर्वे पश्यन्तु कथं रूपेण भवति। अनन्तरं सम्यक् रूपेण मिश्रणं जातं। स्वादिष्टचूर्णं मैगी अत्र अन्तः भवति, सर्वे वयं जानीमः। तर्हि इदानीं स्वादिष्टं चूर्णं ददामि। दत्वा सम्यक् रूपेण मिश्रणं करोमि। सत्यं वदामि, बहु स्वादिष्टं भवति। सर्वे गृहे एकवारं कुर्वन्तु। अस्तु, अनन्तरम् अभवत्। इदानीम् अहम् आनन्देन खादामि। बहु स्वादिष्टं भवति। सर्वे गृहे एकवारं कुर्वन्तु। कथं भवति कामेण्ट् बाक्स् मध्ये सर्वे वदन्तु। परन्तु कोऽपि किमपि न वदति, कथं न जाने। मम उद्देश्यमस्ति संस्कृतभाषायाः प्रचारः च अभवत् इति मम इच्छा। तर्हि अहम् एवं संस्कृतभाषया रन्धनं करोमि, संस्कृतभाषया भ्रमणं करोमि। सर्वं बहु स्वादिष्टं, सत्यं बहु रुचिकरः भवति। सर्वे कुर्वन्तु, वदन्तु कथं भवति। नमो नमः।